दर्शनात्तव गोविन्द नाधिकं वर्तते हरे त्वां वदन्ति सुराध्यक्षं वेदवेद्यं पुरातनम् मुनयो मनुजश्रेष्ठाः तच्छ्रुत्वाहमिहागतः स्वामिन्नच्युत गोविन्द पुराणपुरुषोत्तमा अप्राकृत शरीरोऽसि लीलामानुषविग्रहः त्वामेव सृष्टिकरणे पालने हरणे हरे कारणं प्रकृतेर्योनिं वदन्ति च मनीषिणः जगदेकार्णवं कृत्वा भवानेकत्वमाप्य च जीवकोटिधनं देवा जठरे परिपूरयन् क्रीडते रमया सार्धं रमणीयाङ्गविश्रमः सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रापात् त्वन्मुखाद् विप्रनिचयो बाहुभ्यां क्षत्रमण्डलम् ऊरुभ्यामभवन् वैश्याः पद्भ्याः शूद्राः प्रकीर्तिताः प्रभुस्त्वं सर्वलोकानां देवानामपि योगिनाम् अन्तःसृष्टिकरस्त्वं हि बहिःसृष्टिकरो भवान् नमः श्रीवेङ्कटेशाय नमो ब्रह्मोदराय च नमो नाथाय कान्ताय रमायाः पुण्यमूर्तये नमः शान्ताय कृष्णाय नमस्तेऽद्भुतकर्मणे अप्राकृतशरीराय श्रीनिवासाय ते नमः अनन्तमूर्तये नित्यम् अनन्तशिरसे नमः अनन्तबाहवे श्रीमन् अनन्ताय नमो नमः सरीसृपगिरीशाय परब्रह्मन् नमो नमः इति स्तुत्वा श्रीनिवासं कमनीयकलेवरं विरराम महाराज राजेन्द्रो रणकोविदः स्तोत्रेणानेन सुप्रीता स्तोण्डमानकृतेन च सन्तुष्टः प्राह गोविन्दः श्रीमन्तं राजसत्तमम् राजन्नलमलं स्तोत्रं कृतं परमपावनम् अनेन स्तव राजेन मामर्चन्ति च ये जनाः तेषां तु मम सालोक्यं भविष्यति न संशयः इति श्रीवेङ्कटाचलमाहात्म्ये तोण्डमानकृतं श्रीश्रीनिवासस्तुति सम्पूर्णम् दर्शनात्तव गोविन्द नाधिकं वर्तते हरे त्वां वदन्ति सुराध्यक्षं वेदवेद्यं पुरातनम् मुनयो मनुजश्रेष्ठाः तच्छ्रुत्वाहमिहागतः स्वामिन्नच्युत गोविन्द पुराणपुरुषोत्तमा अप्राकृत शरीरोऽसि लीलामानुषविग्रहः त्वामेव सृष्टिकरणे पालने हरणे हरे कारणं प्रकृतेर्योनिं वदन्ति च मनीषिणः
जगदेकार्णवं कृत्वा भवानेकत्वमाप्य च जीवकोटिधनं देवा जठरे परिपूरयन् क्रीडते रमया सार्धं रमणीयाङ्गविश्रमः सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रापात् त्वन्मुखाद् विप्रनिचयो बाहुभ्यां क्षत्रमण्डलम् ऊरुभ्यामभवन् वैश्याः पद्भ्याः शूद्राः प्रकीर्तिताः प्रभुस्त्वं सर्वलोकानां देवानामपि योगिनाम् अन्तःसृष्टिकरस्त्वं हि बहिःसृष्टिकरो भवान् नमः श्रीवेङ्कटेशाय नमो ब्रह्मोदराय च नमो नाथाय कान्ताय रमायाः पुण्यमूर्तये नमः शान्ताय कृष्णाय नमस्तेऽद्भुतकर्मणे अप्राकृतशरीराय श्रीनिवासाय ते नमः अनन्तमूर्तये नित्यम् अनन्तशिरसे नमः अनन्तबाहवे श्रीमन् अनन्ताय नमो नमः सरीसृपगिरीशाय परब्रह्मन् नमो नमः इति स्तुत्वा श्रीनिवासं कमनीयकलेवरम् विरराम महाराज राजेन्द्रो रणकोविदः स्तोत्रेणानेन सुप्रीता स्तोण्डमानकृतेन च सन्तुष्टः प्राह गोविन्दः श्रीमन्तं राजसत्तमम् राजन्नलमलं स्तोत्रं कृतं परमपावनम् अनेन स्तव राजेन मामर्चन्ति च ये जनाः तेषां तु मम सालोक्यं भविष्यति न संशयः इति श्रीवेङ्कटाचलमाहात्म्ये तोण्डमानकृतं श्रीश्रीनिवासस्तुति सम्पूर्णम्।